ओमापोष्टामयोर्भुव स्नानावृज्ये ददातन महेरणाय चक्षसे यो वः शिवतमो रसः तस्य भाजनतीरवमातरः तस्मा अरङ्गमाम यस्य क्षयाय जिन्मतः आपो जनायथ जनः नागदेवताभ्यर्नमः शुद्धोदकस्नानं समर्पयामि। ओमाप्यायः समेतु ते विश्वतः सोमवृष्टियं भववाजस्य संघते ॐ तच्छम्योरार्णीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुष्यभ्यः ऊर्ध्वं जिगातु भेषजं शं नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः। सहस्रशीर्षा नारायण पुरुषोऽनुष्टुभ अन्त्यया त्रिष्टुभ पुरुषसूक्तेन अभिषेके विनियोगः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो ऋत्वा अत्यतिष्ठदशाङ्गूलं पुरुष एवेदग्नं सर्वं यद्भूतं यच्च भव्यम् ओमाप्यायः समेतु ते विश्वतः सोमवृष्टियं भववाजस्य संगते नागदेवताभ्यं नमः। क्षीरेण स्नानं समर्पयामि क्षीरास्नानानन्तरवेन मध्य मध्ये शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानानन्तरवेन दधिस्नानं च करिष्ये। दधिक्राविण्णोऽकारिशं ज्येष्ठोरस्वस्य वाजिनः सुरभिनो मुखाकरत्प्रणा आयुग्नस्तारिषद नागदेवताभ्यं नमः। दधिस्नानं समर्पयामि ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो ऋत्वा अत्यतिष्ठदशाङ्गूलं पुरुष एवेदग्नं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषानः यदन्नेनातिरोहते एतावानस्य महिमा अतो जायाग्नस्य पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे। श्रीनागदेवताभ्यं नमः। दधिस्नानं समर्पयामि दधिस्नानानन्तरवेन मध्ये मध्ये शुद्धोदकस्नानं शुद्धोदकस्नानानन्तरवेन घृतस्नानं च करिष्ये। घृतं मिमीक्षे घृतमस्य योनिर्घृते स्त्रीतो घृतमवश्यधाम अनुस्वधमावह मादयस्व स्वाह कृतं वृषभवक्षे हव्यं नागदेवताभ्यं नमः। घृतस्नानं समर्पयामि घृतस्नानानन्तरवेन मध्ये मध्ये शुद्धोदकस्नानं शुद्धोदकस्नानानन्तरवेन मधुस्नानं च करिष्ये। ॐ मधुवातार्तायते मधुक्षरन्ते सिन्धवः मार्द्वे नवः सन्तोषते मधुनक्तमुदोषसो मधुमत्पार्थिवं रजः मधोदौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमाग्नुम् अस्तु सूर्यः माद्विर्गावो भवन्तु नः। नागदेवताभ्यं नमः। मधुस्नानं समर्पयामि स्वादुः भवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहृतो नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमाम् अदाभ्यः। नागदेवताभ्यं नमः। शर्करस्नानं समर्पयामि शर्करस्नानानन्तरवेन मध्ये मध्ये शुद्धोदकस्नानं शुद्धोदकस्नानानन्तरवेन महाफलोदकेन स्नानं च करिष्ये। फलपुष्पायास्य पुष्पिणिः
वनस्पते प्रसूदास्थानामञ्चन्तं मदः सहे रत्नानि दासुषे सुवाते सरितावगः चित्रनीमहे नागदेवताभ्यं नमः महाफलोदकेन स्नानम् नागदेवताभ्यं नमः हरिद्रास्नानं च करिष्ये ॐ गौरिर्मिमाया सलिलानि तक्षत्ते कपदे द्विपदे सा चतुष्पदे अष्टापदे नवपदे बभूषि सहस्राक्षरपरमन्नं नागदेवताभ्यं नमः हरिद्रास्नानं समर्पयामि हरिद्रास्नानं पुष्पस्नानं च करिष्ये योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुवान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुवान् भवति नागदेवताभ्यं नमः पुष्पस्नानं